भोदीपदेवरूपस्वरूपकर्मसायं जावत् कर्म समाप्ति स्यात् तावत् स्वस्तिको भव। ॐ पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्पसम्भवे पुष्पे जयां भगिन्ये च ओं स्वाहा नारदमुद्रां प्रदर्श्य पुष्पशोधनं कुर्यात्। ॐ ॐ जगद्घण्टात्मने घण्टापरिगन्धपुष्पागतं सम्पूज्य ॐ नागरी जनितां घण्टाव्रताङ्गेन समन्वितां वदनां। ଜଲ୍ଦି ଜଲ୍ଦି କାଟେ, ପିସ୍ କରିବାକୁ ଟାଇମ୍ ନାହିଁ। ଛୋଟ ଛୋଟ କାଟେ, ଆଜି ପିସ୍। ଏ ଫୋନ୍ଟା ଦିଏ ଜଣେ ଫୋନ୍। ପ୍ରଚୋଦୟାत्। ନମସ୍କାର କରିବେ। ଅଭିବୃଦ୍ଧ୍ୟର୍ଥଂ ସିଦ୍ଧ୍ୟର୍ଥଂ ପୂଜା ସୁରାସୁରେ ସର୍ବବିଘ୍ନ ବିନାଶାୟ ଗଣାଧିପତये ନମଃ। କଳସକୁଶବରାଣାଦିମୟାତ୍ମାଭିସତିର୍ନମଃ। ପୁନର୍ମର୍ଯ୍ୟା ନିବର୍ଦ୍ଧ ସାନ ସହସ୍ର ଲକ୍ଷ ଉଦ୍ଧାରା ପରିବର୍ତ୍ତତି ପୁନର୍ମାମି ସଦାତ୍ରୟୀ अलङ्करणमसि भूयो अलङ्करण मे भूया। कलशोचे नमस्कार करिवे। कलशस्य कण्ठे रुद्र, मुखे विष्णु प्रकर्पिता, अधस्ते मदितो ब्रह्मा, मध्ये मातृगणा स्मृता, कोट्यौ च सागरा सप्तो सप्तति पाच मेदिनी, उदरे सर्वतीर्थानि चिन्तयित्वा प्रपूज्यते। घटस्थान स्थितो भवाः। ॐ गणात्मां गणपतिं हवामहे, त्र्यनं गणपतिं हवामहे, निधिनात्मा निधिपतिं हवामहे। वसो मम प्रतिमावाहयामि, स्थापयामि, अत्रागच्छ, स्थापयामि, अत्रागच्छ। भूर्भुवस्वादित्यादिनवति भूर्मादित्यादिनवग्रहमावाहयामि, स्थापयामि, भूर्भुवस्व इन्द्रादिदशदिवपायेभ्यो नमः, स्थापयमत्रागच्छत। ह्रीं ग्रामदेवताय नमः। ग्रामदेवताय एतादेवतायाः गच्छत यतिष्ठतत्राधिष्ठानं यो मम पूजा गृहाणामाहन संस्थापन सन्निधान सन्निरोधन सकलीकरण हृदयाय नमः। शिरसि स्वाहा। शिखाय कौशकं मनोज्योतिजो शतनादस्य बृहस्पतिर्यज्ञमिमण्डनौतो हरिष्टयज्ञं समिमं विश्वदेवा समादन्दां प्रतिष्ठं गणनाथाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। भूर्भुवस्वगणपत्यादिकोऽधिष्ठातृदेवादिभ्यो प्राणां सुप्रतिष्ठितवरदा भवताम्। ॐ गणनात्मा गणपतिं हवामहे, प्रियाणां त्वां प्रियपतिं हवामहे, विघ्नात्वां वसो भगवणपत्यादि कलशधिष्ठातृदेवादिभ्यो आसनं नमः। पाद्यममोऽर्घ्यं स्वाहा स्वधा। भूर्भुवस्वगणपत्यादि मार्जयामि। भूर्भुवस्वगणपत्यादि कलशधिष्ठातृदेवादिभ्यो शुद्धोदकेन मार्जयामि। गन्धुर्नमः। ଅଦିତିରେ ବସି କାଟୁନୁ। वीक्षणं वृक्षणं कारणं धेनुमुद्रया प्रतिकरणं अहमुद्रया परिणीकरणानि धर्मज्ञानवैराग्यमैश्वर्यब्रह्मणे महालक्ष्मी नमो। प्रियपतिं हवामहे, निघ्नात्वान् निधिपतिं हवामहे। वसो घोरस्वगणपत्यादि स्वाहा। प्राणोपानव्यान समानं प्राणाय स्वाहा। नैवेद्यं निवेदयामि। गणनाथाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। रात्रिकार्थं पुष्पं समर्पयामि। पुष्पाञ्जलिं गृहीत्वा ॐ आयुर्देहि रसो देहि श्रियं देहि त्वमेव च पुत्रं पौत्रं प्रपुत्रं च देहि मे गणनायक। भूर्भुवस्व गणपत्यादि पादपद्मे दुर्गापदराख्यतपुष्पाञ्जलिं समर्पयामि। नमस्कार करिवे। देवेन्द्र मौळी मन्दार मकरन्द कोणारुणा विज्ञानो हरन्तु हेरम्ब चरणाम्बुजरेण जगन्नाथ वृन्दा करिवेन्। जगदानन्दकन्दाय प्रणदार्ते हराय च नीलाचल निवासाय जगन्नाथाय ते नमः। हतभगान् ॐ विष्णु बाँ हात लाग्यो भने विष्णु गङ्गे च जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कुरुक्षेत्रे गया गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि। विश्वकर्मा पूजा होमकर्म संकल्पकाल भवन्त। जल ढालिदियो, ଟିକେ ଢାଳେ। ବାଁ ହାତରେ ପାଟିରେ ରଖ ଆଉ ବିଷ୍ଣୁ ଗଙ୍ଗାଦ୍ୟା ହାତ ମିଲାକ, ବିଷ୍ଣୁ ହାତ ମିଲା କରବା। ବିଷ୍ଣୁ ଗଙ୍ଗାଦ୍ୟା ସହିତ ବିଷ୍ଣୁ ବିଷ୍ଣୁ ହାତ କାହିଁ ଦେଖା ହବ। ବିଷ୍ଣୁ ଶୁକ୍ଳାମ୍ବରଂ ବିଷ୍ଣୁ ଶଶିବର୍ଣ୍ଣଂ ଚତୁର୍ଭୁଜଂ ପ୍ରସନ୍ନଂ ବଦନଂ ଧ୍ୟାୟେ ସର୍ବବିଘ୍ନ ପ୍ରଶାନ୍ତୟେ ସ୍ମୃତେ ସକଳ କଲ୍ୟାଣଂ ଭାଜନଂ ଯତ୍ର ଜାୟତେ ପୁରୁଷଂ ନିତ୍ୟଂ ଭଜାମି ଶରଣଂ ହରି ଶଙ୍ଖଚକ୍ରଗଦାପାଣି ଦ୍ୱାରକାନଳିୟାଚ୍ୟୁତ ଗୋବିନ୍ଦ ପୁଣ୍ଡରୀକାକ୍ଷ ରକ୍ଷ୍ୟମାଂ ଶରଣାଗତ। ବିଷ୍ଣୁ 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 ଅହମ୍ୟାନିବିଷିକ୍ତ ଭୂପ୍ରଦେଶେ ପବିତ୍ର ଭାଦ୍ରବମାସେ ଶୁକ୍ଲେ ପକ୍ଷେ ଅଦ୍ୟ ପବିତ୍ର ତ୍ରୟୋଦଶ୍ୟାଂ ପବିତ୍ର ଚନ୍ଦ୍ରବାସରେ ଯଥା ନାମ ନକ୍ଷତ୍ରେ କନ୍ୟରାଶो ଦିତେ ଶ୍ରୀଭାସ୍କର ଯଥାରାଶ ଚନ୍ଦ୍ରବସୀ ଏବଂ ଯଥା ସ୍ଥାନବସ୍ଥିତେ ଶୁଭମାଦି ଗ୍ରହ ଯୋଗ ଲଗ୍ନାକରଣ ଏବଂ ପୂର୍ବଗତ ଏବଂ ବିଦ୍ଧ ବିଧି ବିଶେଷଣ ବିଶିଷ୍ଟାୟାଂ ଶୁଭକାଶ୍ୟପାଦିପୁତ୍ରାणां सर्वेषां जनानां प्रतिनिधिभूतोऽहं भरद्वाजसुपुत्रेण सुलता कार्तिक चन्द्रदासस्य इष्टदेवता विश्वकर्मा पूजन अर्चन होम कर्म संकल्पमहं करि ढालिके पात्री उल्टेन तापर रख। अस्मिन् संकल्पिते कर्मणि सिद्धिरस्तु तन्मे मनः शिव संकल्पमस्तु। नमस्कार करिवे। ओं यज्जाग्रत दूरमुदीति दैवं तदसप्तस्य तथैवैते दुरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। संकल्पितार्थ कर्मफलसिद्धय सन्तु क्वाटमातुद्य स्वस्ति पुण्याहं पुण्याहं एवमस्तु विज्ञापयामुच्यतां शुभं भवतु राज्ञ प्रजानं। ওই তু দাগ থাকবে ফুলমালা, সে ফুলমালা ঠাকুর নিয়ে পড়ছি, ପଛରେ ପଡ଼ିବ। ଶୁଭଂ ରାଜ୍ୟ ପ୍ରଜାନାଂ ଶାନ୍ତିରେ ଭବତୁ। ଧୂପ ଲାଗିବନି ସେ ଲଗେଇବେ ନା ଧୂପ ମୁଁ କିଏ ଲଗେଇବ? ହଁ, ରାଜ୍ୟ ପ୍ରଜାନାଂ ଶାନ୍ତିରେ ଭବତୁ। ଦେ ଧୂପଟା ଲଗେଇଦେ। କାଶ୍ୟପାଦିପୁତ୍ରାଣାं सर्वेषां कर्मवृन्दानां प्रतिनिधिभूतोऽहं भरद्वाजसपुत्रेण श्रीमता कार्तिकचन्द्रदासस्य इष्टदेवता विश्वकर्मा पूजन अर्चन शान्तिक होमकर्म आरम्भ क्रियते यदा तदा तारमान ग्रह नक्षत्राणाम् अमृतयोगस्तु सर्वे नवग्रहाः एकादश शुभं भवतु, शुभानि भवन्तु। विष्णुनमद इत्यादि एवं पूर्व एवं विविधि विशेषण विशिष्टायां शुभपुण्यतीर्थौ भरद्वाजसूत्रेण श्रीमान् नवकुमार शर्मा अहमद विश्वकर्मा पूजा अर्चन कर्मणि विभागाख्यत पुष्पद्रव्य पवित्र सहितेन आचार्य कर्म कर्तुम् आचार्यत्वेन त्वामहं ऋणे नमस्कार करिया। ये टमाटर शक्रस्य बृहस्पति तथा आचार्य भवोदिजाम्। ओं गायत्र्या विश्वामित्र ऋषि गायत्री छन्द सविता देवता लीन्मेजं यं सगति भरद्वाजोत्तर श्रीमानवकुमार शर्माहं पूजाधिकार प्राप्त्यर्थं तथा शुद्धि गायत्री मन्त्र विनियोग। ॐ भुवं भुव ॐ स्वं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ आयाहि वरदे देवी त्र्यक्षरे ब्रह्मवादिनी गायत्री छन्दसा माता स्वयं ब्रह्म गुरु मंत्र जप करो। ओं गृहाणां सिद्धिर्भवतु मे देवी तत्प्रसादा सुरेश्वरी। ओं भूर्भुवस्व विश्वकर्मणे नमः। या गच्छ अत्राधिष्ठानं मम पूजाद्वार आवाहन संस्थापन सन्निधान सन्निरोधन सकलीकरण हृदयाय नमः शिरसे स्वाहा शिखाय वेङ्कट कवचाय वस्त्राफलधिनमुद्रया महामुद्रया परिवेकरणानि। ହାତ ଫାତ କାହାର ବାଜିବ ଏ ହାତ ବାଜିବ କାହାର? ମନୋଜ୍ୟତି ଦୋଷତାମାଦସ୍ୟ ବୃହସ୍ପତି ମଙ୍ଗଳମस्तु वरिष्ठदक्षं शनिमङ्गलधातो विश्वदेवा समाधन्तं उर्वतिष्ठ विभुरस्व। अस्मिन् प्रतिमायां विश्वकर्मणे आसनं नमः। विश्वकर्मणे पादासनं नमः। विश्वकर्मणे पाद्यं नमः। अर्घ्यं स्वाहा स्वधा पञ्चा ଭାଇଟା ଉପରିଆ ଟାଙ୍ଗିଥିଲେ ହେଇଥାନ୍ତା। ଛାଡ଼। ସପରିବାର ସହିତାୟ। पंचामृतेन स्नानं समर्पयामि। पुनः शुद्धोदकेन भूर्भुवः।